अथ 84तमः सर्गः। ततो निविष्टाम् ध्वजनीम् गङ्गामन्वाश्रिताम् नदीम् निषादराजो दृष्ट्वैव ज्ञातीम् सपरितोऽब्रवीत् महतीयमितः सेना सागराभा प्रदृश्यते नास्याम् तमवगच्छामि मनसापि विचिन्तयन् यदा न खलु दुर्बुद्धिर्भरतः स्वयमागतः स एष हि महाकायः कोविदारध्वजो रथे बन्धयिष्यति वा पाशैरथवास्मान् वधिष्यति अनुदाशरथिम् रामम् पित्रा राज्याद्विवासितम् सम्पन्नाम् श्रियमन्विच्छंस्तस्य राज्यः सुदुर्लभाम् भरतः कैकयीपुत्रो हन्तुम् समधिगच्छति भर्ता चैव सखा चैव रामो दाशरथिर्मम तस्यार्थकामाः सन्नद्धा गङ्गानूपे प्रतिष्ठत तिष्ठन्तु सर्वदाशाश्च गङ्गामन्वाश्रिता नदीम् बलयुक्ता नदी रक्षा मांसमूलफलाशनाः नावाम् शतानाम् पञ्चानाम् कैवर्तानाम् शतम् सन्नद्धानाम् तथा यूनाम् तिष्ठन्त्वित्यभ्यचोदयत् यदि तुष्टस्तु भरतो रामस्येह भविष्यति इयम् स्वस्तिमती सेना गङ्गामद्य तरिष्यति इत्युक्तोपायनम् गृह्य मत्स्य मांसमधूनि च अभिचक्राम भरतम् निषादाधिपतिर्गुहः तमायान्तम् तु सम्प्रेक्ष्य सूतपुत्रः प्रतापवान् भरताय च चक्षेथ समयज्ञो विनीतवत् एष ज्ञातिसहस्रेण स्थपतिः परिवारितः कुशलो दण्डकारण्ये वृद्धो भ्रातुश्च ते सखा तस्मात् पश्यतु काकुत्स्थत्वान्निषादाधिपो गुहः असंशयम् विजानीते यत्र तौ रामलक्ष्मणौ एतत्तु वचनम् श्रुत्वा सुमन्त्राद्भरतः शुभम् उवाच वचनम् शीघ्रम् गुहः पश्यतु मामिति लब्ध्वानुज्ञाम् सम्प्रहृष्टो ज्ञातिभिः परिवारितः आगम्य भरतम् प्रह्वो गुहो वचनमब्रवीत् निष्कुटश्चैव देशोऽयम् वञ्चिताश्चापि ते वयम् निवेदयाम ते सर्वम् स्वके दाशगृहे वस अस्ति मूलफलम् चैतन्निषादैः स्वयमर्जितम् आर्द्रम् शुष्कम् तथा मांसम् वन्यम् चोच्चावचम् तथा आशंसे स्वाशिता सेना वत्स्यत्येनाम् निभावरीम् अर्चितो विविधैः कामैः श्वः सैन्यो गमिष्यसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 84तमः सर्गः।